श्री स्वामी समर्थ. गणपती अथर्व शीर्ष ध्यान मंत्र. वक्रतुंड महाकाय सूर्यकोटी समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा. शांती मंत्र. ओम भद्रं कर्णभिः शृणुयाम देवा भद्रपशुमार्विजयत्रा स्थैर्यंगतुष्टवासातनुभिः वैशं देवहितं यदाय. ओम स्वस्ति न इंद्र वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नक्षत्र अरिष्टनेमिः स्वस्ति न बृहस्पति ददातु. ओम शांती शांती शांती. मूलमंत्र. नमस्ते गणपते तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वचनी सत्यं वचनी अवत्वं माम वक्तारम श्रोतारम धातारम धातारम अवानुचानम शिष्याव पश्चाताताव पुरस्ताताव उत्तराताताव दक्षिणाताताव चौदवर्तता अवधारता सर्वतो मां पाहि पाहि समन्तात. तं वाङ्मय सत्वं चिन्मया त्वमानन्द सत्वं ब्रह्ममयः तं सच्चिदानन्ददित्योऽसि तं प्रत्यक्ष ब्रह्मासि तं ज्ञानमयो विज्ञानमयसि सर्वजगदीतं तत्तो जायते सर्वजगदीतं ततिष्ठति सर्वजगदीतं तयि लयमेषयति सर्वजगदीतं तयि प्रत्योति तं भूमिरापो नलो नीलो नभः तं चत्वारि वाक्पदानि तं गुणत्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं तं शक्तित्रयात्मका त्वां योगिनी ध्यायिनीति नित्यं तं ब्रह्मा तं विष्णु तं रुद्रस्तमिन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं बहिर्भुवस्वरं गणादिपुरमुच्चान् वर्णादिं तन्तरन् सरहापर्तरार्धनदुलसितं तारणेन श्रद्धमेतत्त्वानुसरूपं गकारपुररूपाकारमध्यरूपानुस्वारश्रातरूपं बिन्दुरुतरूपं नादा संधानं सहिता संध्या शोषा गणेश विद्या गणकरुषा निच्युतगाय छंदा गणपतिदेवता. ओम गणपताय हे नमः. ओम एकदंताय युग्मये वक्रतुंडाय धीमहि तन्नो दन्ती प्रचोदयात्. एकदन्तं चतुरस्तं पाशकुशं धारणीं रथं च वरदं हस्तबिभ्राणं शक्धोजं रक्तलम्बोदरं शर्वकर्णं रक्तवासनं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपर्जितं भक्तानुकम्पिनं देव जगत्कर्माच्युताविर्भूतं सुषुट्यदे प्रकृतिपुरुषात् परयोध्यायित्यो नित्यं स्वयोगियोगिनां वरहा. नमो रात्पये नमः गणपते नमः बृहस्पते नमस्ते सुलंबोदरे एकदंताय विघ्नाशे शिवसुताय श्री वरदमूर्तये नमो नमः. मूलमंत्र. ओम नमस्ते गणपते तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वखलिदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वचने सत्यं वचने अवत्वं माम वक्तारमव श्रोतारमव धातारमव अनुचानमव शिष्याव पश्चाताताव पुरस्तात् अवोत्तराताताव दक्षिणाताताव चौदवर्तताताव धराता सर्वतो मां पाहि पाहि समन्तात. त्वं वाङ्मय सत्वं चिन्मया त्वमानन्द सत्वमयं ब्रह्ममया त्वं सच्चिदानन्ददित्योऽसि तं प्रत्यक्ष ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयसि सर्वजगदीतं तत्तो जायते सर्वजगदीतं ततिष्ठति सर्वजगदीतं तयि लयमेषयति सर्वजगदीतं तयि प्रत्योति त्वं भूमिरापो नलो नीलो नभः तं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं तं शक्तित्रयात्मका त्वां योगिनो ध्यायिनीति नित्यं तं ब्रह्मा तं विष्णु तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं बहिर्भुवस्वरं गणादिपुरमुच्चान् वर्णादिं तदन्तरम् अनुस्वारः परत्तरः अर्धनुदिलसितं तारणं श्रद्धमेतत्त्वानुसरूपं गकारपूर्वरूपम् अकारमध्यरूपम् अनुस्वारश्रातरूपं बिन्दुरुतरूपं नादः संधानं सहिता संध्या शोषः गणेशविद्या गणकः निच्युतगायत्री छन्दः गणपतिदेवता. ओम गणपते नमः. ओम एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ती प्रचोदयात्. एकदन्तं चतुर्हस्तं पाशंकुशं धारणीं रथं च वरदनं हस्तं बिभ्राणं शक्धोजं रक्तलम्बोदरं शूर्पकर्णं रक्तवासनं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपर्जितं भक्तानुकम्पिनं देवजगत्कर्माच्युत आविर्भूतं च सृष्टियादे प्रकृतिपुरुषात् पर एव ध्यायिति यो नित्यं स योगी योगिनां वरः. नमो रातपये नमो गणपते नमः प्रमत्पते नमस्ते अस्तु लंबोदरे एकदंताय विघ्नाशिने शिवसुताय श्री वरदमूर्तये नमो नमः.
ओम नमस्ते गणपते तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं ऋतं वचनी सत्यं वचनी अवत्वं माम् अववक्तारम् अवशोतारम् अवधातारम् अवधातारम् अवानुचानम् अवशिष्य अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोदवर्ततात् अवाधरातात् सर्वतो मां पाहि पाहि समन्तात् तं वाङ्मयसत्त्वं चिन्मयः त्वमानन्दसत्त्वमयं ब्रह्ममयः त्वं सच्चिदानन्ददित्योऽसि त्वं प्रत्यक्षब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदितं तत्तो जायते सर्वजगदितं ततिष्ठति सर्वजगदितं त्वयि लयमेषयति सर्वजगदितं त्वयि प्रत्योति त्वं भूमिरापो नलो नीलो नभः तं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं तं ब्रह्मा तं विष्णु तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं बहिर्भुवस्वरं गणादिपूर्वमूर्च्छानि वर्णादिं तदन्तरम् अनुस्वारः परतरः अर्धनितुलसितं तारणिं श्रद्धम् एतत्त्वनुस्वरूपं गकारोपूर्वरूपम् अकारो मध्यरूपम् अनुस्वारश्रातरूपं बिन्दुरुतरूपं नादा सन्धानं सहिता संध्या शोषा गणेशविद्या गणकारुषिः निच्चुर्तगायत्री छन्दः गणपतिदेवता ॐ गणपतये नमः ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशकुशं धारणिं रदं च वरदं हस्तबिभ्राणमशुद्धोजं रक्तलम्बोदरं शूर्पकर्णं रक्तवासनं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपर्जितं भक्तानुकम्पिनं देवज्जगत्कार्माच्युत्वा विर्भूतं च षट्योदे प्रकृतिपुरुषात् परयोध्यायितो नित्यं स योगियोगिनां वरः नमो व्रातपये नमो गणपते नमः प्रमत्पते नमस्तेऽस्तु लंबोदराय एकदन्ताय विघ्ननाशिनी शिवसुताय श्रीवरदमूर्तये नमो नमः। मूलमंत्र ओम नमस्ते गणपते तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं ऋतं वचनी सत्यं वचनी अवत्वं माम् अवक्तारम् अवशोतारम् अवधातारम् अवधातारम् अवानुचानम् अवशिष्य अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोदवर्ततात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात् तं वाङ्मयसत्त्वं चिन्मयः त्वमानन्दसत्त्वमयं ब्रह्ममयः त्वं सच्चिदानन्ददित्योऽसि त्वं प्रत्यक्षब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वजगदितं तत्तो जायते सर्वजगदितं ततिष्ठति सर्वजगदितं त्वयि लयमेषयति सर्वजगदितं त्वयि प्रत्योति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं तं ब्रह्मा तं विष्णु तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं बहिर्भुवस्वरं गणादिपूर्वमुच्चान् वर्णादिं तदन्तरम् अनुस्वारः परतरः अर्धनितुलसितं तारणिं श्रद्धमेतत्त्वानुस्वरूपं गकारो पूर्वरूपम् अकारो मध्यरूपम् अनुस्वारश्रातरूपं बिन्दुरुतरूपं नादा सन्धानं सहिता संध्या शोषा गणेशविद्याः गणकः ऋषि निचुर्तगायत्री छन्दः गणपतिदेवता ॐ गणपतये नमः ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशं कुशं धारणिं रदं च वरदं हस्तबिभ्राणमशुद्धोजं रक्तलम्बोदरं शूर्पकर्णं रक्तवासनं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपर्जितं भक्तानुकम्पिनं देवज्जगत्कारम् अच्युतम् आविर्भूतं च सृष्ट्यादे प्रकृतिपुरुषात् पर एवं
ध्यायेति यो नित्यं स योगी योगिनां वरः। नमो व्रातपये नमो गणपतये नमः प्रमथपते नमस्तेऽस्तु लंबोदराय एकदन्ताय विघ्नशिवसुताय श्री वरदमूर्तये नमो नमः। मूलमंत्र ओम नमस्ते गणपतये तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वखल्विदं ब्रह्मासि तं साक्षात् आत्मासि नित्यं ऋतं वचनी सत्यं वचनी अवत्वमाम् अवक्तारमव श्रोतारमव धातारमव धातारम् अवानुचानमव शिष्याव पश्चातात् अव पुरस्तात् अव उत्तरातात् अव दक्षिणातात् अव चौदवर्ततात् अव धरातात् सर्वतो मां पाहि पाहि समन्तात् तं वाङ्मय सत्वं चिन्मया त्वमानन्दसत्वमयं ब्रह्ममयः तं सच्चिदानन्ददित्योऽसि तं प्रत्यक्ष ब्रह्मासि तं ज्ञानमय विज्ञानमयसि सर्वजगदितं ततो जायते सर्वजगदितं ततिष्ठति सर्वजगदितं तैलमेषेति सर्वजगदितं तयि प्रत्युत तं भूमिरापो नलो नीलो नभः तं चत्वारि वाक्पदानि तं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थित्योऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनी ध्यायिनीति नित्यं तं ब्रह्मा तं विष्णु तं रुद्रस्तमिन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं बहिर्भुवस्वरम् गणादिपुरमुच्चान् वर्णादिं तन्तरानुसरः परतरादनदिसितं तार्ण्यं श्रद्धमे तत्त्वानुसरूपं गकारोपूर्वरूपम् अकारो मध्यरूपम् अनुस्वारश्रातरूपं बिन्दुरुतरूपं नादा सन्धानं सहिता संध्या शोषा गणेशविद्या गणकारुषि निचूर्त गायत्री छंदः गणपतिदेवता ओम गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुरस्तं पाशं कुशं धारणिं रथं च वरदं हस्तबिभ्राणं शक्तोजं रक्तलम्बोदरं शूर्पकर्णं रक्तवासनं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपर्जितं भक्तानुकम्पिनं देवजगत्कारम् अच्युतम् आविर्भूतं च सृष्टियोदे प्रकृतिपुरुषात् पर एवं ध्यायेति यो नित्यं स योगी योगिनां वरः। नमो व्रातपये नमो गणपतये नमः प्रमथपते नमस्तेऽस्तु लंबोदराय एकदन्ताय विघ्नाशिने शिवसुताय श्री वरदमूर्तये नमो नमः। मूलमंत्र ओम नमस्ते गणपते तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षात् आत्मासि नित्यं ऋतं वचनी सत्यं वचनी अवत्वमाम् वक्तारमव श्रोतारमव धातारमव धातारमव अवानुचानमव शिशव पश्चात् अव पुरस्तात् अव उत्तरातात् अव दक्षिणातात् अव चौद्दवर्ततात् अव धरातात् सर्वतो मां पाहि पाहि समन्तात् त्वं वाङ्मय सत्वं चिन्मया त्वमानन्दसत्वं ब्रह्ममयः त्वं सच्चिदानन्ददित्योऽसि त्वं प्रत्यक्ष ब्रह्मासि त्वं ज्ञानमय विज्ञानमयोऽसि सर्वजगदितं ततो जायते सर्वजगदितं ततिष्ठति सर्वजगदितं तैलमेषेति सर्वजगदितं तयि प्रत्योति त्वं भूमिरापो नलो नीलो नभः तं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थित्योऽसि नित्यं तं शक्तित्रयात्मकः त्वां योगिनो ध्यायिनीति नित्यं त्वं ब्रह्मा तं विष्णु तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं बहिर्भुवस्वरं गणादिपुरमुच्चान् वर्णादिं तन्तरानुसरः परतरः अर्धनिदिलसितं तारण्यं श्रद्धमेतत्त्वम् अनुसरूपं गकारो पूर्वरूपम् अकारो मध्यरूपम् अनुस्वारश्रातरूपं बिन्दुरुतरूपं नादः सन्धानं सहिता संध्या शोषः गणेशविद्या गणकारुष्यः
निचूर्त गायत्री छंदा गणपती देवार्था. ओम गणपतये नमः. मैकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्तिः प्रचोदयात्. एकदन्तं चतुरहस्तं पाशकुशं धारणीं रथं च वरदं हस्तबिभ्राणं शक्धोजं रक्तलंबोदरं शूर्पकर्णकं रक्तवासनं रक्तगन्धानुलिप्तं रक्तपुष्पे सुपर्जितं भक्तानुकंपिनं देवजगत्कारमाच्युत आविर्भूत सृष्टियादौ प्रकृति पुरुषात् परया एवं ध्यायेति यो नित्यं स योगिनां वरः. नमो रातपये नमो गणपते नमः प्रमथपते नमस्ते सुलंबोदराय एकदन्ताय विघ्नाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः. मूलमंत्र. ओम नमस्ते गणपतये. तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वखल्विदं ब्रह्मासि. त्वं साक्षात् आत्मासि नित्यं मृतं वचने सत्यं वचने अवत्वं मां वक्तारमवशोतारमवदातारमवधातारम् अवानुचानमशिष्य पश्चाताताव पुरस्तात् अवुत्तरातात् अवदक्षिणातात् अवचोदवर्ततात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात्. तं वाङ्मयसत्त्वं चिन्मया त्वमानन्दसत्त्वं ब्रह्ममयः. तं सच्चिदानन्ददित्योऽसि तं प्रत्यक्षब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि. सर्वजगदितं तत्तो जायते सर्वजगदितं ततिष्ठति सर्वजगदितं त्वयि लयमेषयति सर्वजगदितं त्वयि प्रत्योति. तं भूमिरापो नलो नीलो नभः तं चत्वारि वाक्पदानि तं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितियोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनो ध्यायन्ति नित्यं. त्वं ब्रह्मा त्वं विष्णु तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं बहिर्भुवः सुरं गणादिपुरमच्चान्वर्णादिं तन्तरानुसरः परतरः अर्धनिदुलसितं तार्णिं श्रद्धमेतत्त्वानुसरूपं गकारो पूर्वरूपम् अकारो मध्यरूपम् अनुस्वारश्वातरूपं बिन्दुरुतरूपं नादः सन्धानं सहिता संध्या शोषः गणेशविद्या गणका ऋषिः निचूर्त गायत्री छन्दः गणपति देवार्थ. ओम गणपतये नमः. ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्. एकदन्तं चतुर्हस्तं पाशंकुशं धारणीं रथं च वरदं हस्तं बिभ्राणं मुषग्धोजं रक्तलंबोदरं शूर्पकर्णं रक्तवासनं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपर्जितं भक्तानुकंपिनं देवजगत्का अच्युतम् आविर्भूतं च सृष्टियादौ प्रकृति पुरुषात् परैव ध्यायति यो नित्यं स योगिनां वरः. नमो रातपये नमो गणपते नमः प्रमथपते नमस्ते सुलंबोदराय एकदन्ताय विघ्नाशिने शिवसुताय श्री वरदमूर्तये नमो नमः. मूलमंत्र. ओम नमस्ते गणपतये. तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वखल्विदं ब्रह्मासि. त्वं साक्षात् आत्मासि नित्यं मृतं वचने सत्यं वचने अवत्वं माम् अववक्तारमवशोतारम् अवधातारम् अवानुचानमशिष्य पश्चातात् पुरस्तात् उत्तरातात् दक्षिणातात् अवचोदवर्ततात् अवधरातात् सर्वतो मां पाहि पाहि समन्तात्. तं वाङ्मयसत्त्वं चिन्मया त्वमानन्दसत्त्वं ब्रह्ममयः. तं सच्चिदानन्ददित्योऽसि तं प्रत्यक्षब्रह्मासि तं ज्ञानमयो विज्ञानमयोऽसि. सर्वजगदितं तत्तो जायते सर्वजगदितं तिष्ठतिं सर्वजगदितं त्वयि लयमेषयति सर्वजगदितं त्वयि प्रत्योति. तं भूमिरापो नलो नीलो नभः तं चत्वारि वाक्पदानि तं गुणत्रयातीतः तं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारस्थितियोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनी ध्यायन्ति नित्यं. तं ब्रह्मा तं विष्णु तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं बहिर्भुवः स्वरं गणादिपुरमुच्चान्वर्णादिं तन्तरानुसरः परतरादनुदुलसितं तारणिं श्रद्धमेतत्त्वानुसरूपं
गकारो पूर्वरूपम अकारो मध्यरूपम अनुस्वार श्रातरूपम बिंदुरूतरूपम नादा संधानम सहिता संध्या शोषा गणेशविद्या गणकारुष्या निचूर्त गायत्री छंदा गणपती देवार्थ ओम गणपते नमः ओम एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुरहस्तं पाशकुशं धारणिं रथं च वरदं हस्तबिभ्राणं शक्दोजं रक्तलम्बोदरं शूर्पकर्णं रक्तवासनं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपर्जितं भक्तानुकम्पिनं देवजगत्कारमच्युतम् आविर्भूतं च सृष्टिजाते प्रकृति पुरुषात् परैव ध्यायेति यो नित्यं स योगी योगिनां वरः नमो रातपये नमो गणपते नमः प्रमथपते नमस्ते अस्तु लंबोदर एकदंताय विघ्नाशने शिवसुताय श्रीवरदमूर्तये नमो नमः ओम मूलमंत्र ओम नमस्ते गणपते तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वचनी सत्यं वचनी अवत्वमामव वक्तारमव श्रोतारमव धातारमव धातारमव अनुचानमव शिष्य अव पश्चातात अव पुरस्तात् अव उत्तरातात अव दक्षिणातात अव चौथवर्ततात अवधराता सर्वतो मां पाहि पाहि समन्तात तं वाङ्मय सत्वं चिन्मयः त्वमानन्दसत्वं ब्रह्ममयः तं सच्चिदानन्दद्वितीयोऽसि तं प्रत्यक्ष ब्रह्मासि तं ज्ञानमय विज्ञानमयसि सर्वजगदितं तत्त्वजायते सर्वजगदितं ततिष्ठति सर्वजगदितं तैलेमेषेति सर्वजगदितं तयि प्रत्योति तं भूमिरापो नलो नीलो नभः तं चत्वारि वाक्पदानि तं गुणत्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः त्वं मूलाधारस्थितियोऽसि नित्यं तं शक्तित्रयात्मका त्वां योगिनी ध्यायिनीति नित्यं तं ब्रह्मा तं विष्णु तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं बहिर्भुवास्वरं गणादिपुरमुच्चान् वर्णादिं तन्त्रानुसरः परतरार्धनिर्दिशतं तार्ण्यं श्रद्धमेतत्त्वानुसरूपं गकारो पूर्वरूपम् अकारो मध्यरूपम् अनुस्वार श्रातरूतं बिन्दुरूतरूपं नादा संधानं सहिता संध्या शोषा गणेशविद्या गणगा ऋषी निचूर्त गायत्री छंदः गणपती देवार्थ ओम गणपतये नमः ओम एकदंताय विद्महे वक्रतुंडाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुरस्तं पाशंकुशं धारणीं रथं च वरदं हस्तं बिभ्राणं शक्दोजं रक्तलम्बोदरं शूर्पकर्णं रक्तवासनं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपर्जितं भक्तानुकम्पिनं देवजगत्कारमाच्युताविर्भूतं च सृष्टिजाते प्रकृति पुरुषात् परैवं ध्यायेत्यो नित्यं स योगी योगिनां वरः नमो रातपये नमो गणपते नमः प्रमथपते नमस्ते अस्तु लंबोदराय एकदंताय विघ्नाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः मूलमंत्र ओम नमस्ते गणपते तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वचनी सत्यं वचनी अवत्वमाम् अवक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अनुचानम् अवशिष्य अवपश्चात् अवपुरस्तात् अवोत्तरात् अवदक्षिणात् अवचोद्धवर्ततात् अवधरात् सर्वतो मां पाहि पाहि समन्तात् तं वाङ्मय सत्वं चिन्मयः त्वमानन्दसत्वं ब्रह्ममयः तं सच्चिदानन्दद्वितीयोऽसि तं प्रत्यक्ष ब्रह्मासि तं ज्ञानमय विज्ञानमयसि सर्वजगदितं तत्त्वजायते सर्वजगदितं ततिष्ठति सर्वजगदितं तैलेमेषेति सर्वजगदितं तयि प्रत्योति तं भूमिराप नलो नीलो नभः तं चत्वारि वाक्पदानि तं गुणत्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारस्थितियोऽसि नित्यं
त्वं शक्तित्रयात्मका त्वां योगिनी ध्यायिनीति नित्यं तं ब्रह्मा तं विष्णु तं रुद्रस्तमिन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं बहिर्भुवस्वरं गणादिपुरमुच्चान्वर्णादिं तन्तरानुसरः परतरहार्धनितिलुसितं तार्ण्यं श्रद्धं एतत्त्वानुस्वरूपं गकारो पूर्वरूपम् अकारो मध्यरूपम् अनुस्वारश्रातरूपं बिन्दुरूतरूपं नादासन्धानं सहिता संध्या शोषा गणेशविद्या गणका ऋषिः निचूर्तगायत्री छन्दः गणपतिदेवर्ता ॐ गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुरस्तं पाशकुशं धारनिम्रदं च वरदं हस्तबिभ्राणं मुषग्धोजं रक्तलम्बोदरं शूर्पकर्णं रक्तवासनं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपर्जितं भक्तानुकम्पिनं देवजगत्कार्माच्युत आविर्भूतं च सृष्टियदे प्रकृतिपुरुषात् परैवं ध्यायितो नित्यं स्वयोगी योगिनां वरः। नमो रातपे नमो गणपते नमः परमदपते नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्नाशिनी शिवसुताय श्री वरदमूर्तये नमो नमः। मूलमंत्र ओम नमस्ते गणपते तमेव प्रत्यक्षं तत्त्वमसि तमेव केवलं कर्तासि तमेव केवलं धर्तासि तमेव केवलं हर्तासि तमेव सर्वकल्विदं ब्रह्मासि तं साक्षादात्मासि नित्यं मृतं वचने सत्यं वचने अवत्वं मामव वक्तारमव श्रोतारमव दातारमव अवानुचनमव शिष्याव पश्चाताव पुरस्ताताव उत्तराताव दक्षिणाताव चौदवर्तता अवधरता सर्वतो मां पाहि पाहि समन्तात तं वाङ्मय सत्वं चिन्मया त्वमानन्दसत्त्वमयं ब्रह्ममयः तं सच्चिदानन्दितोऽसि तं प्रत्यक्ष ब्रह्मासि तं ज्ञानमय विज्ञानमयोऽसि सर्वजगदीतं तत्तो जायते सर्वजगदीतं ततिष्ठति सर्वजगदीतं तैलमेषेति सर्वजगदीतं तै प्रत्योति तं भूमिरापो नलो नीलो नभः तं चत्वारि वाक्पदानि तं गुणत्रयातीतः तं देहत्रयातीतः तं कालत्रयातीतः तं मूलाधारस्थितोऽसि नित्यं तं शक्तित्रयात्मकः त्वां योगिनो ध्यायिनीति नित्यं तं ब्रह्मा तं विष्णु तं रुद्रस्तं इन्द्रस्तं अग्निस्तं वायुस्तं सूर्यस्तं चन्द्रमास्तं बहिर्भुवस्वरं गणादिपुरमुच्चान्वर्णादिं तन्तरानुसरः परतरादनतुलसितं तार्ण्यं श्रद्धमेतत्त्वानुस्वरूपं गकारो पूर्वरूपम् अकारो मध्यरूपम् अनुस्वारो श्रातरूपं बिन्दुरूतरूपं नादः सन्धानं सहिता संध्या शोषा गणेशविद्या गणका निचूर्तगायत्री छन्दः गणपतिदेवर्ता ॐ गणपतये नमः। ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तं चतुर्हस्तं पाशकुशं धारणीं रथं च वरदं हस्तबिभ्राणमशुग्धोजं रक्तलम्बोदरं शूर्पकर्णं रक्तवासनं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पे सुपर्जितं भक्तानुकम्पिनं देवजगत्कार्माच्युत आविर्भूतं च सृष्टियदे प्रकृतिपुरुषात् एवं ध्यायिति यो नित्यं स योगिनां वरः। नमो रातपे नमो गणपते नमः प्रमथपते नमस्तेऽस्तु लम्बोदराय एकदन्ताय विघ्नाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। श्री स्वामी समर्थ। फलश्रुती एतद् अथर्वशीर्षोदीते स ब्रह्मभूयोत कल्पते स सर्वतः सुखमेधते स सर्वविघ्नान् स पञ्चमहापापात् प्रमोचते सायं धियानो दिवसकृतं पापं नाशयति प्रातर्धियानो रात्रिकृतं पापं नाशयति सायं प्रातः प्रयुजान अपापो भवति सर्वद्रा धियानो पविघ्नो भवति धर्मार्थकाममोक्षं च वन्दिति इदम् अथर्वशिष्यया न देहं यो यदि महास्तास्ति स पापीयान् भवति सहस्रवर्तनात् यं काममधीते तं तमेन साधयते अनेन गणपतिमभिश्चित्ते स वाग्मी भवति चतुर्थामनश्रन जपीति स विद्यावान् भवति इत्यत्वर्णं वाक्यं ब्रह्मादावर्णं विद्यात् स
तन बिभेति कदाचनेति। यो दुर्वाङ्कुर्यर्जति स वैश्रवणोपमो भवति। यो लाजयजति स यशवान् भवति। स मेधावान् भवति। यो मोदकसहस्रेण यजति स वच्चति फलं वाप्नोति। यः सायसमिद्भिर्जति स सर्वलभते स सर्वलभते। अष्टब्रह्मणान् सम्यग्गृहीत्वां सूर्यवर्चस्वी भवीत्। सूर्यग्रहे महानद्या प्रतिमासन्धियो वा जपत्वा सिद्धमन्त्रो भवति। महाविद्यात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते। स सर्वविद् भवति स सर्वं विद् भवति। यः एवं वेद इत्यापनिषद। शांति मंत्र। ओम भद्रं कर्णिभिः शृणुयाम। देवाः भद्रं पश्येमार्भिर्जत्राः स्थैर्यङ्गतुष्टवासाः तनूभिः वैश्यं देवहितं यदायुः। ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषः विश्ववेदाः स्वस्ति नक्षत्रारिष्टनेमिः स्वस्ति न बहुस्वस्ति ददातु। ॐ सहनावन्तु सहना भुक्तो सवीर्या कुर्वावहे तेजस्विनावदितम् अस्तु मा विद्विषावहे। ॐ शान्तिः शान्तिः शान्तिः। श्री स्वामी समर्थ। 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 गणपति बप्पा मोरया। मंगल मूर्ति मोरया।